श्रीत्रैलोक्यविजया अपराजितास्तोत्रम् ॐ नमोपराजितायै ॐ अस्या वैष्णव्याः अजिताया महाविद्यायाः वामदेवबृहस्पतिमार्कण्डेयारशयः गायत्र्युष्णिगनुष्ठुब्रहती छन्दांसि लक्ष्मीनृसिंहो देवता ॐ क्लीं श्रीं ह्रीं बीजं हुं शक्तिः सकलकामनासिद्ध्यर्थम् अपराजिता विद्यामन्त्रपाठे विनियोगः ॐ नीलोत्पलदलश्यामां भुजङ्गाभरणान्वितां शुद्धस्फटिकसङ्काशां चन्द्रकोटिनिभाननां शङ्खचक्रधरां देवीं वैष्णवीमपराजिताम् बालेन्दुशेखरां देवीं वरदा भजदायिनीं नमस्कृत्यपपाठयिनां महातपाः मार्कण्डेय उवाच शृणुष्वमुनयः सर्वे सर्वकामार्थसिद्धिदाम् असिद्धसाधनीं देवीं वैष्णवीमपराजिताम् ॐ नमो नारायणाय ॐ नमो भगवते वासुदेवाय नमोऽस्त्वनन्ताय सहस्रशीर्षायने क्षीरोदार्णवशायिने शेषभोगपर्यङ्काय गरुडवाहनाय अमोघाय अजाय अजिताय पीतवाससे ॐ वासुदेव संकर्षण प्रद्युम्न अनिरुद्ध हयग्रीव मत्स्य कूर्म वराह नृसिंह अच्युत वामन त्रिविक्रम श्रीधर राम राम राम, राम वरद वरद वरदोभव नमोस्तुते, नमोस्तुते, स्वाहा ॐ असुरदैत्ययक्षराक्षसभूतप्रेतपिशाच कूष्माण्डसिद्धयोगिनी डाकिनीशाकिनीस्कन्दग्रहान् उपग्रहान्नक्षत्रग्रहांश्चान्यान् हन हन पच पच मथ मथ विध्वंसय विध्वंसय विद्रावय विद्रावय चूर्णय चूर्णय शङ्खेन चक्रेण वज्रेण शूलेन मुसलेन हलेन भस्मीकुरु कुरु स्वाहा ॐ सहस्रबाहो सहस्रप्रहरणायुध जय जय विजय विजय अजित अमित अपराजित अप्रतिहत सहस्रनेत्र ज्वलज्वल प्रज्वल, प्रज्वल प्रज्वल विश्वरूप बहुरूप मधुसूदन महावराह महापुरुष वैकुण्ठ नारायण पद्मनाभ गोविन्द दामोदर हृषीकेश केशव सर्वासुरोत्सादन सर्वभूतवशङ्कर सर्वदुस्वप्नप्रभेदन सर्वयन्त्रप्रभञ्जन सर्वनागविमर्दन सर्वदेवमहेश्वर सर्वबन्धविमोक्षन सर्वाहितप्रमर्दन सर्वज्वरप्रणाशन सर्वग्रहनिवारण सर्वपापप्रशमन जनार्दन नमोऽस्तु ते स्वाहा विष्णोरियमनुप्रोक्ता सर्वकामफलप्रदा सर्वसौभाग्यजननी सर्वभीतिविनाशिनी सर्वैश्च पठितां सिद्धैर्विष्णोः परमवल्लभा नानया सदृशं किञ्चिद्दुष्टानां नाशनं परम् विद्यारहस्या कथिता वैष्णव्येषा पराजिता पठनीया प्रशस्ता वैसाक्षात् साक्षात्सत्त्वगुणाश्रया ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत्सर्वविघ्नोपशान्तये अथातः सम्प्रवक्ष्यामि ह्यभयामपराजितां या शक्तिर्मामकीवत्सरजोगुणमयी मता सर्वसत्त्वमयी साक्षात् सर्वमन्त्रमयीचया या स्मृता पूजिता जप्ता न्यस्ता कर्मणियोजिता सर्वकामदुघा वत्सशृणुष्वैतां प्रवीमिते य इमामपराजिताम् परमवैष्णवीमप्रतिहतां पठति सिद्धां स्मरति सिद्धां महाविद्यां जपति पठति शृणोति स्मरति धारयति कीर्तयति वा न तस्याग्निवायुवज्रोपदाशनिवर्षभयं न समुद्रभयं न ग्रहभयम् न चोरभयं न शत्रुभयं न शापभयं वा भवेत् क्वचिद्रात्र्यन्धकारस्त्रीराजकुलविद्वेषिविषगरगरदवशीकरण विद्वेषोच्चाटनवधबन्धनभयं वा न भवेत् एतैर्मन्त्रैरुदाहृतैः सिद्धैः संसिद्धपूजितैः ॐ नमोऽस्तुते अभये अनघे अजिते अमिते अमृते अपरे अपराजिते पठति सिद्धे जयति सिद्धे स्मरति सिद्धे एकोनाशीतितमे एकाकिनि निश्चेतसि सुद्रुमे सुगन्धे उमे ध्रुवे अरुन्धति गायत्रि सावित्रि जातवेदसि मानस्तोके सरस्वति धरणि धारणि सौदामणि अदिति दिति विनते गौरि गान्धारि मातङ्गि कृष्णे यशोदे सत्यवादिनि ब्रह्मवादिनि कालि कपालिनि करालनेत्रे भद्रे निद्रे सत्योपयाचनकरि स्थलगतं जलगतम् अन्तरिक्षगतम् वा मां रक्ष सर्वोपद्रवेभ्यः स्वाहा यस्याः प्रणश्यते पुष्पं गर्भो वा पतते यदि म्रियते बालको यस्याः काकवन्ध्या च या भवेत् धारयेद्या इमाम् विद्यामेतैर्दोषैर्न लिप्यते गर्भिणी जीववत्सा स्यात्पुत्रिणी स्यान्न संशयः भूर्जपत्रे त्विमाम् विद्याम् लिखित्वा गन्धचन्दनैः एतैर्दोषैर्न लिप्येत सुभगा पुत्रिणी भवेत् रणे राजकुले द्यूते नित्यम् तस्य जयो भवेत् शस्त्रम् वारयते ह्येषा समरे काण्डदारुणे गुल्मशूलाक्षिरोगाणां क्षिप्रं नाश्यति च व्यथां शिरोरोगज्वराणां च नाशिनी सर्वदेहिनाम् इत्येषा कथिता विद्या अभयाख्या एतस्या स्मृतिमात्रेण भयं क्वापि न जायते नोपसर्गा न रोगाश्च न योधा नापि तस्कराः न राजानो न सर्पाश्च न द्वेष्टारो न शत्रवः यक्षराक्षसवेताला न शाकिन्यो न च ग्रहाः अग्नेर्भयं न वाताच्च न समुद्रान्न कार्मणं वा शत्रुकृतं वशीकरणमेव च उच्चाटनं स्तम्भनं च विद्वेषणमथापि वा न किञ्चित् प्रभवेत्तत्र यत्रैषा वर्तते भया पठेद्वा यदि वा चित्रे पुस्तके वा मुखेऽथ हृदि वा द्वारदेशे वा वर्तते ह्यभयः हृदये विन्यसे देताम् ध्यायेद्देवीञ्चतुर्भुजाम् रक्तमाल्याम्बरधराम् पद्मरागसमप्रभाम् पाशाङ्कुशाभयवरैरलङ्कृतसुविग्रहाम् साधकेभ्यः प्रयच्छन्तीं मन्त्रवर्णामृतान्यपि नातः परतरम् किञ्चिद्वशीकरणमुत्तमम् रक्षणम् पावनं चापि नात्र कार्या विचारणा प्रातः कुमारिकाः पूज्याः खाद्यैराभरणैरपि तदिदम् वाचनीयं स्यात्तत्प्रीत्या प्रीयते तु माम् ओम् अथा तत्सम्प्रवक्ष्यामि विद्यामपि महाबलां सर्वदुष्टप्रशमनीं सर्वशत्रुक्षयङ्करीं दारिद्र्यदुःखशमनीं दौर्भाग्यव्याधिनाशिनीं भूतप्रेतपिशाचानां यक्षगन्धर्वरक्षसां डाकिनी शाकिनी स्कन्दकूष्माण्डानां च नाशिनीं महारौद्रीं महाशक्तिं सद्यः प्रत्यजकारिणीं गोपनीयं प्रयत्नेन सर्वस्वं पार्वतीपतेः तामहन्ते प्रवक्ष्यामि सावधा नमनाशृणो एकान्हिकं द्व्यन्हिकं च चातुर्थिकार्धमासिकं द्वैमासिकं त्रैमासिकं वा तथा चातुर्मासिकम् पाञ्चमासिकं षाण्मासिकं वातिकपैत्तिकज्वरं श्लैष्मिकं सा तथैव सततज्वरं मौहूर्तिकं पैत्तिकं शीतज्वरं विषमज्वरं द्व्यन्हिकं त्र्यन्हिकं त्र्यह्हिकं चैवज्वरमेकाह्हिकं तथा क्षिप्रं नाशयते नित्यं स्मरणादपराजिता ॐ ह्रीं हन हन कालिशरशर गौरिधं धं विद्ये आलेताले माले गन्धे बन्धे पच विद्ये नाशय नाशय पापं हर हर संहारय वा दुःखस्वप्नविनाशिनि कमलस्थिते विनायकमातः संध्ये दुन्दुभिनादे मानसवेगे चक्रिनी गदिनी वज्रिनी शूलिनी शूलिनि अपमृत्युविनाशिनि विश्वेश्वरी द्रविडि द्राविडि द्रविणी द्राविनि केशवदयिते पशुपतिसहिते दुन्दुभिदमनि दुर्मदमनि शबरि किराति मातङ्गि ॐ द्रं द्रं ज्रं ज्रं क्रं क्रं तुरु ॐ द्रं कुरु कुरु येमां प्रत्यक्षं परोक्षं वा तान् सर्वान् दमदम मर्दय मर्दय तापय तापय गोपय गोपय पातय पातय शोषयशोषय उत्सादयोत्सादय ब्रह्माणि वैष्णवि माहेश्वरि कौमारि वाराहि नारसिंहि ऐन्द्रि चामुण्डे महालक्ष्मि वैनायिकि औपेन्द्रि आग्नेयि चण्डि नैरृति वायव्ये सौम्ये ऐशानी ऊर्ध्वमधोरक्ष प्रचण्डविद्ये इन्द्रोपेन्द्रभगिनि ॐ नमो देवि जये विजये शान्तिस्वस्तितुष्टिपुष्टिविवर्धिनि कामाङ्कुशे कामदुघे प्रदे सर्वभूतेषु मां प्रियं कुरु कुरु स्वाहा आकर्षिणि आवेशनि ज्वालामालिनि रमणिरामणि धरणिधारिणि तपनितापिनि मदनिमादिनि शोषणि सम्मोहिनि नीलपताके महानीले महागौरी महाश्रिये महाचान्द्रि महासौरि महामायूरी आदित्यरश्मि जाह्नवि यमघंटे किणिकिणि चिन्तामणि सुगन्धे सुरभे सुरासुरोत्पन्ने सर्वकामदुघे यद्यथामनीषितं कार्यं तन्ममसिध्यतु स्वाहा ॐ स्वाहा ॐ भू ॐ स्वस्वाः ॐ महस्वाहा ॐ जनस्वाहा ॐ तपःस्वाहा ॐ सत्यं स्वाः ॐ भूर्भुवस्वस्वाः यत एवागतं पावं तत्रैव प्रतिगच्छतु स्वाहेत्योम् महाविद्या वैष्णवी चापराजिता स्वयं विष्णुप्रणीता च सिद्धेयं पाठतः सदा एषा महाबला नामकथिता ते पराजिता नानया सदृशी रक्षा त्रिषु लोकेषु विद्यते तमोगुणमयीसाक्षाद्रौद्रीशक्तिरियंमता कृतान्तोऽपि यतो भीतः पादमूले व्यवस्थितः मूलाधारेण्यसेदेताम् रात्रावेणां च संस्मरेत् नीलजीमूतसङ्काशां तडित्कपिलकेशिकाम् उद्यदादित्यसङ्काशां नेत्रत्रयविराजितां शक्तिं त्रिशूलं शङ्खं च पानपात्रं च बिभ्रतीं व्याघ्रचर्मपरीधानां किङ्किनीजालमण्डितां धावन्तीं गगनस्यान्तःपादुकाहितपादकां दंष्ट्राकरालवदनां व्यालकुण्डलभूषितां व्यात्तवक्त्राम्लज्जिह्वां भ्रुकुडीकुटिलालकाम् स्वभक्तद्वेषिणां रक्तं पिबन्तीं पानपात्रतः सप्तधातून् शोषयन्तीं क्रूरदृष्ट्या विलोकनात् त्रिशूलेन च तज्जिह्वां कीलयन्तीं मुहुर्मुहुः पाशेन बद्ध्वा तं साधमानवन्तीं तदन्तिके अर्धरात्रस्य समये देवीं ध्यायेन्महाबलाम् यस्य यस्य वदेन्नामजपेन्मन्त्रं निशान्तके तस्य तस्य तथावस्थां कुरुते सापि योगिनी ॐ बले महाबले असिद्धसाधनी स्वाहेति अमोघां पठति सिद्धां श्रीवैष्णवीम् अथ श्रीमदपराजिता विद्यां ध्यायेत् दुःस्वप्ने दुरारिष्टे च दुर्निमित्ते तथैव च व्यवहारे भवेत् सिद्धिः पठेद्विघ्नोपशान्तये यदत्र पाठे जगदम्बिके मया विसर्गबिन्दवक्षरहीनमीडितम् तदस्तु सम्पूर्णतमम् प्रयान्तु मे सङ्कल्पसिद्धिस्तु सदैव जायताम् तव तत्त्वम् न जानामि कीदृशासि महेश्वरि यादृशासि महादेवि तादृशायै नमो नमः